रक्षामनाकृत प्रतिगृह्यतम् ओम भूर्भुवः मंडप मातृकपिनं पाद्योपदं समर्पयामि हस्तोर्गं समर्पयामि मुखकमले आत्मनिं समर्पयामि सर्वांगे वरुण स्नानं समर्पयामि। एक चमची दूध चढ़ाई दीजिए। काम ध्यान समुद्भूत देवेशी पितृ ददामि पयो ददामि देवेशी स्नानंत प्रतिगृह्यतम् पुरुषा विश्ववेदः स्वस्ति रक्षा रक्षोरिष्टनेमि स्वस्ति नो बृहस्पति तथापि चोखा लगे हाँ मैं वो पशु हो शेयर થઈ જાય ને હું જોયા પૂછી ખરું પાણીનું નથી પૂછ્યું ને ચાનું શું આવે સમજ આપણે તો ઘર નથી ત્યાં શું લેવા આવ્યો હું